श्री वश्यवाराही स्तोत्रम्। ध्यानम्। तारे तारिणी देवी विश्वजननी प्रौढप्रतापान्विते, तारे दिक्षु विपक्षयक्षदलिनी वाचाचला वारुणी, लक्ष्मीकारिणी कीर्तिधारिणी महासौभाग्यसन्दायिनी, रूपं देहि यशश्च सततम् वश्यं जगत्यावृतम्। अथ स्तोत्रम्। अश्वारूढे रक्तवर्णे स्मितसौम्या मुखाम्बुजे, राज्यस्त्री सर्वजन्तूनां वशीकरणनायिके, वशीकरणकार्यार्थं पुरा देवेन निर्मितम्। तस्माद्वश्यवाराही सर्वान् मे वशमानय, यथा राजा महाज्ञानं वस्त्रं धान्यं महावसु, मह्यं ददाति वाराही यथा त्वं वशमानय। अन्तर्बहिश्च मनसि व्यापारेषु सभाषु च, यथा मामेवं स्मरति तथा वश्यं वशं कुरु। चामरं दोलिकां छत्रं राजचिह्नानि यच्छति, अभीष्टं सम्प्रदो राज्यं यथा देवी वशं कुरु। मन्मथा स्मरणाद् रामा रतिर्यातु मया सह, स्त्रीरत्नेषु महत्प्रेम तथा जनय कामदे। मृगपक्ष्यादयाः सर्वे मां दृष्ट्वा प्रेम मोहिताः, अनुगच्छति मामेव त्वत्प्रसादात् दयां कुरु। वशीकरणकार्यार्थं यत्र यत्र प्रयुञ्जति, सम्मोहनार्थं वर्धित्वा तत्कार्यं तत्र कर्षय। वशमस्तीति चैवात्र वश्यकार्येषु दृश्यते, तथा मां कुरु वाराही वश्यकार्य प्रदर्शय। वशीकरणबाणास्त्रं भक्त्या पद्धिनिवारणम्, तस्माद्वश्यवाराही जगत् सर्वं वशं कुरु। वश्यस्तोत्रमिदं देव्या त्रिसन्ध्यं यः पठेन्नरः, अभीष्टं प्राप्नुयात् भक्तो रमां राज्यं यथापि वः। इति अथर्वशिखायां वश्यवाराही स्तोत्रम्।